अथ द्वितीयः सर्गः। कृतातिथ्योऽथ रामस्तु सूर्यस्योदयनम् प्रति आमन्त्र्य समुनीन् सर्वान् वनमेवान्वगाहत। नानामृगगणाकीर्णमृक्षशार्दूलसेवितम् ध्वस्तवृक्षलता गुल्मम् दुर्दर्शसलिलाशयम् निष्कूजमानशकुनिचिल्लिकागणनादितम् लक्ष्मणानुचरो रामो वनमध्यम् ददर्शः। सीतया सह काकुत्स्थस्तस्मिन् घोरमृगायुते ददर्श गिरिशृङ्गाभम् पुरुषादम् महास्वनम् गभीराक्षम् महावक्त्रम् विकटम् विकटोदरम् बीभत्सम् विषमम् दीर्घम् विकृतम् घोरदर्शनम् वसानम् चर्म वैयाघ्रम् वसार्द्रम् रुधिरोक्षितम् त्रासनम् सर्वभूतानाम् व्यादितास्यमिवान्तकम् त्रीन् सिंहांश्चतुरो व्याघ्रान् द्वौ वृकौ पृषताम् दश सविषाणम् वसादिग्धम् गजस्य च शिरो महत् अवसज्यायसे शूले विनदन्तम् महास्वनम् स रामम् लक्ष्मणम् चैव सीताम् दृष्ट्वा च मैथिलीम् अभ्यधावत्सु सङ्क्रुद्धः प्रजाः काल इवान्तकः सकृत्वा भैरवन्नादम् चालयन्निव मेदिनीम् अङ्केनादाय वैदेहीमपक्रम्य तदाब्रवीत् युवाम् जटाचीरधरौ सभार्यौ क्षीणजीवितौ प्रविष्टौ दण्डकारण्यम् शरचापासि पाणिनौ कथम् तापसयोर्वाञ्च वासः प्रमदया सह अधर्मचारिणौ पापौ कौ युवाम् मुनिदूषकौ अहम् वनमिदम् दुर्गम् विराधो नाम राक्षसः चरामि सायुधो नित्यमृषिमांसानि भक्षयन् इयम् नारीवरारोहा मम भार्या भविष्यति युवयोः पापयोश्चाहम् पास्यामि रुधिरम् वृधे तस्यैवम् ब्रुवतो दुष्टम् विराधस्य दुरात्मनः श्रुत्वा सगर्वितम् वाक्यम् सम्भ्रान्ता जनकात्मजा सीता प्रवेपितोद्वेगात् प्रवाते कदली यथा ताम् दृष्ट्वा राघवः सीताम् विराधाङ्कगताम् शुभाम् अब्रवील्लक्ष्मणम् वाक्यम् मुखेन परिशुष्यता पश्य सौम्य नरेन्द्रस्य जनकस्यात्मसम्भवाम् मम भार्याम् शुभाचाराम् विराधाङ्के प्रवेशिताम् अत्यन्तसुखसंवृद्धाम् राजपुत्रीम् यशस्विनीम् यदभिप्रेतमस्मासु प्रियम् वरवृतम् च यत् कैकेय्यास्तु सुसंवृत्तम् क्षिप्रमद्यैव लक्ष्मणा या न तुष्यति राज्येन पुत्रार्थे दीर्घदर्शिनी ययाहम् सर्वभूतानाम् प्रियः प्रस्थापितो वनम् अद्येदानीम् स कामासा या माता मध्यमा मम परस्पर्शात्तु वैदेह्या न दुःखतरमस्ति मे पितुर्विनाशात् सौमित्रे स्वराज्यहरणात् तथा इति ब्रुवति काकुत्स्थे बाष्पशोकपरिप्लुतः अब्रवील्लक्ष्मणः क्रुद्धो रुद्धो नाग इव श्वसन् अनाथ इव भूतानाम् नाथस्त्वम् वासवोपमः मया प्रेष्येण काकुत्स्थ किमर्थम् परितप्यसे शरेण निहतस्याद्य मया क्रुद्धेन रक्षसः विराधस्य गतासोर्हि महीपास्यति शोणितम् राज्यकामे मम क्रोधो भरते यो बभूवः तम् विराधे विमोक्ष्यामि वज्री वज्रमिवाचले मम भुजबलवेगवेगितः पततु शरोऽस्य महान्महोरसी व्यपनयतु तनोश्च जीवितम् पततु ततश्च महीम् विघूर्णितः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे द्वितीयः सर्गः।